ओम श्री विष्णवे नमः। अथ श्री समस्त पापनाशक स्तोत्रम्। पुष्करो वाचः। विष्णवे विष्णवे नित्यं विष्णवे विष्णवे नमः। नमामि विष्णुं चित्तस्थं अहंकारगतिं हरिं। चित्तस्थमीशमव्यक्तम् अनन्तं पराजितं। विष्णुमीड्यमशेषेण अनादिनिधनं विभुं। विष्णुश्चित्तगतो यन्मे विष्णुर्बुद्धिगतश्च यच्चाहंकारगो विष्णु यद्विष्णुमयि संस्थितः। करोति कर्मभूतोऽसौ स्थावरस्य चरस्य च। तत्पापं नाशमायातु तस्मिन्नेव हि चिन्तिते। ध्यातो हरति यत् पापं स्वप्ने दृष्टस्तु भावनात्। तमुपेन्द्रमहं विष्णुं प्राणतार्तिहरं हरिं। जगत्यस्मिन् निराधारे मज्जमाने तमस्यधः। हस्तावलम्बनं विष्णुं प्रणमामि परात्परं। सर्वेश्वरेश्वर विभो परमात्मन्नधोक्षजा। हृषीकेश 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 नमोस्तुते। नृसिंहानन्त गोविन्द भूतभावन केशवा। दुरुक्तं दुष्कृतं ध्यातं समयाधं नमोस्तुते। यन्मया चिन्तितं दुष्टं स्वचित्तवशवर्तिना। अकार्यमहदत्युग्रं तत्क्षमं नय केशवा। ब्रह्मण्यदेव गोविन्द परमार्थपरायण। जगन्नाथ जगद्दत्ता पापं प्रस्मयाच्युता। यथा परब्रह्मे साह्याह्ने मध्याह्ने च यथा निशि। कायेन मनसा वाचा कृतं पापं जानता जानता च हृषीकेश पुण्डरीकाक्ष माधवा। नामत्रयोच्चारणतः पापं यातु मम क्षयं। शरीरं मे हृषीकेश पुण्डरीकाक्ष माधवा। पापं प्रशमयात्वं वाकृतं मम माधवा। यद्भुञ्जन् यत्स्वपन् तिष्ठन् गच्छन् जागर्य यदा स्थितः। कृतवान् पापमधाहं कायेन मनसा गिरा। यत्स्वल्पमपि यत् स्थूलं कुयोन्यनरकावहं। तद्यातु प्रशमं सर्वं वासुदेवानुकीर्तनात्। परं ब्रह्म परं धाम पवित्रं परमं च यत्। तस्मिन् प्रकीर्तिते विष्णु यत्पापं तत्प्रणश्यतु। यत्प्राप्य नान्यवर्तन्ते गन्धस्पर्शादिवर्जितं। सूर्यस्तत्पदं विष्णुस्तत्सर्वं समयद्वधम्। पापप्रणाशनं स्तोत्रं यः पठेत् शृणुयादपि। शारीरैर्मानसैर्वाग्यैः कृतैः पापैः प्रमुच्यते। सर्वपापग्रहादिभ्यो याति विष्णोः परं पदं। तस्मात् पापे कृते जप्यं स्तोत्रं सर्वाधमर्दनं। प्रायश्चित्तमधौधानां स्तोत्रं निवृत्तकृते वरम्। प्रायश्चित्तैः स्तोत्रजपैर्वृतैः नश्यति पातकम्। श्रीनारायणार्पणमस्तु। पुष्करो वाचः। विष्णवे विष्णवे नित्यं विष्णवे विष्णवे नमः। नमामि विष्णुं चित्तस्थं अहंकारगतिं हरिं।
चित्तस्थमीशमव्यक्तम् अनन्तमपराजितं विष्णुमीड्यमशेषेण अनादिनिधनं विभुं विष्णुश्चित्तगतो यन्मे विष्णुर्बुद्धिगतश्च यच्चाहङ्कारगो विष्णुर्यद्विष्णुमयि संस्थितः करोति कर्मभूतोऽसौ स्थावरस्य चरस्य च तत्पापं नाशमायातु तस्मिन्नेव हि चिन्तिते ध्यातो हरति यत् पापं स्वप्ने दृष्टस्तु भावनात् तमुपेन्द्रमहं विष्णुं प्राणतार्तिहरं हरिं जगत्यस्मिन् निराधारे मज्जमाने तमस्यधः हस्तावलम्बनं विष्णुं प्रणमामि परात्परं सर्वेश्वरेश्वर विभो परमात्मन्नधोक्षजा हृषीकेश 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 नमोस्तुते नृसिंहानन्त गोविन्द भूतभावन केशवा दुरुक्तं दुष्कृतं ध्यातं समयाधं नमोस्तुते यन्मया चिन्तितं दुष्टं स्वचित्तवशवर्तिना अकार्यमहदत्युग्रं तत्क्षमं नय केशवा ब्रह्मण्यदेव गोविन्द परमार्थपरायण जगन्नाथ जगद्दत्त पापं प्रस्मयाच्युत यथा परब्रह्मे साह्याह्ने मध्याह्ने च यथा निशि कायेन मनसा वाचा कृतं पापं जानता च हृषीकेश पुण्डरीकाक्ष माधवा नामत्रयोच्चारणतः पापं यातु मम क्षयं शरीरं मे हृषीकेश पुण्डरीकाक्ष माधवा पापं प्रशमयात्त्वं वाकृतं मम माधवा यद्भुञ्जन् यत् स्वपन् तिष्ठन् गच्छन् जागर्य यदा स्थितः कृतवान् पापमधाहं कायेन मनसा गिरा यत् स्वल्पमपि यत् स्थूलं कुयोन्यनरकावहं तद्यातु प्रशमं सर्वं वासुदेवानुकीर्तनात् परं ब्रह्म परं धाम पवित्रं परमं च यत् तस्मिन् प्रकीर्तिते विष्णु यत्पापं तत्प्रणश्यतु यत्प्राप्य नान्यवर्तन्ते गन्धस्पर्शादिवर्जितं सूर्यस्तत्पदं विष्णुस्तत्सर्वं समयद्वधम् पापप्रणाशनं स्तोत्रं य पठेत् शृणुयादपि शारीरैर्मानसैर्वाग्यैः कृतैः पापैः प्रमुच्यते सर्वपापग्रहादिभ्यो याति विष्णोः परं पदं तस्मात् पापे कृते जप्यं स्तोत्रं सर्वादमर्दनं प्रायश्चित्तमधौधानां स्तोत्रं निवृत्तकृते वरं प्रायश्चित्तैः स्तोत्रजपैर्वृतैः नश्यति पातकम् श्रीनारायणार्पणमस्तु। पुष्करो वाचः विष्णवे विष्णवे नित्यं विष्णवे विष्णवे नमः नमामि विष्णुं चित्तस्थम् अहङ्कारगतिं हरिं चित्तस्थमीशमव्यक्तम् अनन्तमपराजितं विष्णुमीड्यमशेषेण अनादिनिधनं विभुं विष्णुश्चित्तगतो यन्मे विष्णुर्बुद्धिगतश्च यच्चाहङ्कारगो विष्णुर्यद्विष्णुमयि संस्थितः करोति कर्मभूतोऽसौ
स्थावरस्य चरस्य च तत्पापं नाशमायातु तस्मिन्नेव हि चिन्तिते ध्यातो हरति यत् पापं स्वप्ने दृष्टस्तु भावनात् तमुपेन्द्रमहं विष्णुं प्राणतार्तिहरं हरिं जगत्यस्मिन् निराधारे मज्जमाने तमस्यधः हस्तावलम्बनं विष्णुं प्रणमामि परात्परं सर्वेश्वरेश्वर विभो परमात्मन्नधोक्षजा हृषीकेश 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 नमोस्तुते नृसिंहानन्त गोविन्द भूतभावन केशवा दुरुक्तं दुष्कृतं ध्यातं समयादं नमोस्तुते यन्मया चिन्तितं दुष्टं स्वचित्तवशवर्तिना अकार्यमदत्युग्रं तच्छमं नय केशवा ब्रह्मण्यदेव गोविन्द परमार्थपरायण जगन्नाथ जगद्दत्ता पापं प्रस्मयाच्युता यथा परं ब्रह्मे साह्याह्ने मध्याह्ने च यथा निशि कायेन मनसा वाचा कृतं पापं जानता च हृषीकेश पुण्डरीकाक्ष माधवा नामत्रयोच्चारणतः पापं यातु मम क्षयं शरीरं मे हृषीकेश पुण्डरीकाक्ष माधवा पापं प्रशमयात्वं वाकृतं मम माधवा यद्भुञ्जन् यत् स्वपन् तिष्ठन् गच्छन् जागर् यदा स्थितः कृतवान् पापमधाहं कायेन मनसा गिरा यत् स्वल्पमपि यत् स्थूलं कुयोन्यनरकावहं तद्यातु प्रशमं सर्वं वासुदेवानुकीर्तनात् परं ब्रह्म परं धाम पवित्रं परमं च यत् तस्मिन् प्रकीर्तिते विष्णु यत् पापं तत् प्रणश्यतु यत् प्राप्य नान्यवर्तन्ते गन्धस्पर्शादिवर्जितं सूर्यस्तत्पदं विष्णुस्तत्सर्वं समयद्वधम् पापप्रणाशनं स्तोत्रं या पठेत् शृणुयादपि शारीरैर्मानसैर्वाग्यैः कृतैः पापैः प्रमुच्यते सर्वपापग्रहादिभ्यो याति विष्णोः परं पदं तस्मात् पापे कृते जप्यं स्तोत्रं सर्वादमर्दनं प्रायश्चित्तमधौधानां स्तोत्रं निवृत्तकृते वरं प्रायश्चित्तैः स्तोत्रजपैर्वृतैर्नश्यति पातकम् श्रीनारायणार्पणमस्तु। पुष्करो वाचः विष्णवे विष्णवे नित्यं विष्णवे विष्णवे नमः नमामि विष्णुं चित्तस्थम् अहंकारगतिं हरिं चित्तस्थमीशमव्यक्तम् अनन्तमपराजितं विष्णुमीड्यमशेषेण अनादिनिधनं विभुं विष्णुश्चित्तगतो यन्मे विष्णुर्बुद्धिगतश्च यच्चाहंकारगो विष्णु यद्विष्णुमयि संस्थितः करोति कर्मभूतोऽसौ स्थावरस्य चरस्य च तत्पापं नाशमायातु तस्मिन्नेव हि चिन्तिते ध्यातो हरति यत् पापं स्वप्ने दृष्टस्तु भावनात् तमुपेन्द्रमहं विष्णुं प्राणतार्तिहरं हरिं जगत्यस्मिन् निराधारे
मज्जमाने तमस्यधः हस्तावलम्बनं विष्णुं प्रणमामि परात्परं सर्वेश्वरेश्वर विभो परमात्मन्नधोक्षजा हृषीकेश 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 नमोस्तुते नृसिंहानंत गोविंद भूतभावन केशवा दुरुक्तं दुष्कृतं ध्यातं समयादं नमोस्तुते यन्मया चिन्तितं दुष्टं स्वचित्तवशवर्तिना अकार्यमहदत्युग्रं तच्छमं नय केशवा ब्रह्मण्यदेव गोविन्द परमार्थपरायण जगन्नाथ जगद्दत्ता पापं प्रस्मयाच्युता यथा परं ब्रह्मे साह्याह्ने मध्याह्ने च यथा निशि कायेन मनसा वाचा कृतं पापं जानता च हृषीकेश पुण्डरीकाक्ष माधवा नामत्रयोच्चारणतः पापं यातु मम क्षयं शरीरं मे हृषीकेश पुण्डरीकाक्ष माधवा पापं प्रशमयात्वं वाकृतं मम माधवा यद्भुञ्जन् यत् स्वपन् तिष्ठन् गच्छन् जाग्रत् यदा स्थितः कृतवान् पापमधाहं कायेन मनसा गिरा यत् स्वल्पमपि यत् स्थूलं कुयोन्यनरकावहं तद्यातु प्रशमं सर्वं वासुदेवानुकीर्तनात् परं ब्रह्म परं धाम पवित्रं परमं च यत् तस्मिन् प्रकीर्तिते विष्णु यत्पापं तत्प्रणश्यतु यत्प्राप्य नान्यवर्तन्ते गन्धस्पर्शादिवर्जितं सूर्यस्तत्पदं विष्णुस्तत्सर्वं समयद्वधम् पापप्रणाशनं स्तोत्रं या पठेत् शृणुयादपि शारीरैर्मानसैर्वाग्यैः कृतैः पापैः प्रमुच्यते सर्वपापग्रहादिभ्यो याति विष्णोः परं पदं तस्मात् पापे कृते जप्यं स्तोत्रं सर्वादमर्दनं प्रायश्चित्तमधौधानां स्तोत्रं निवृत्तकृते वरं प्रायश्चित्तैः स्तोत्रजपैर्व्रतैर्नश्यति पातकम् श्रीनारायणार्पणमस्तु। पुष्करो वाचः विष्णवे विष्णवे नित्यं विष्णवे विष्णवे नमः नमामि विष्णुं चित्तस्थं अहंकारगतिं हरिं चित्तस्थमीशमव्यक्तम् अनन्तमपराजितं विष्णुमीड्यमशेषेण अनादिनिधनं विभुं विष्णुश्चित्तगतो यन्मे विष्णुर्बुद्धिगतश्च यच्चाहंकारगो विष्णु यद्विष्णुमयि संस्थितः करोति कर्मभूतोऽसौ स्थावरस्य चरस्य च तत्पापं नाशमायातु तस्मिन्नेव हि चिन्तिते ध्यातो हरति यत् पापं स्वप्ने दृष्टस्तु भावनात् तमुपेन्द्रमहं विष्णुं प्राणतार्तिहरं हरिं जगत्यस्मिन्निराधारे मज्जमाने तमस्यधः हस्तावलम्बनं विष्णुं प्रणमामि परात्परं सर्वेश्वरेश्वर विभो परमात्मन्नधोक्षजा हृषीकेश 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 नमोस्तुते नृसिंहानंत गोविंद भूतभावन केशवा
दुरुक्तं दुष्कृतं ध्यातं समयाधं नमोऽस्तुते यन्मया चिन्तितं दुष्टं स्वचित्तवशवर्तिना अकार्यमहदत्युग्रं तत्क्षमं नय केशवा ब्रह्मण्यदेव गोविन्द परमार्थपरायण जगन्नाथ जगद्दत्त पापं प्रस्मयाच्युता यथा परब्रह्मे साह्याह्ने मध्याह्ने च यथा निशि कायेन मनसा वाचा कृतं पापं जानता च हृषीकेश पुण्डरीकाक्ष माधवा नामत्रयोच्चारणतः पापं यातु ममक्षयं शरीरं मे हृषीकेश पुण्डरीकाक्ष माधवा पापं प्रशमयात्वं वाकृतं मम माधवा यद्भुञ्जन् यत्स्वपन् तिष्ठन् गच्छन् जागर्य यदा स्थितः कृतवान् पापमधाहं कायेन मनसा गिरा यत्स्वल्पमपि यत् स्थूलं कुयोन्यनरकावहं तद्यातु प्रशमं सर्वं वासुदेवानुकीर्तनात् परं ब्रह्म परं धाम पवित्रं परमं च यत् तस्मिन् प्रकीर्तिते विष्णु यत्पापं तत्प्रणश्यतु यत्प्राप्य नान्यवर्तन्ते गन्धस्पर्शादिवर्जितं सूर्यस्तत्पदं विष्णुस्तत्सर्वं समयद्वधम् पापप्रणाशनं स्तोत्रं यः पठेत् शृणुयादपि शारीरैर्मानसैर्वाग्यैः कृतैः पापैः प्रमुच्यते सर्वपापग्रहादिभ्यो याति विष्णोः परं पदं तस्मात् पापे कृते जप्यं स्तोत्रं सर्वादमर्दनं प्रायश्चित्तमधौधानां स्तोत्रं निवृत्तकृते वरं प्रायश्चित्तैः स्तोत्रजपैर्व्रतैः नश्यति पातकम् श्रीनारायणार्पणमस्तु। पुष्करो वाचः विष्णवे विष्णवे नित्यं विष्णवे विष्णवे नमः नमामि विष्णुं चित्तस्थम् अहंकारगतिं हरिं चित्तस्थमीशमव्यक्तम् अनन्तमपराजितं विष्णुमीड्यमशेषेण अनादिनिधनं विभुं विष्णुश्चित्तगतो यन्मे विष्णुर्बुद्धिगतश्च यच्चाहंकारगो विष्णुर्यद्विष्णुमयि संस्थितः करोति कर्मभूतोऽसौ स्थावरस्य चरस्य च तत्पापं नाशमायातु तस्मिन्नेव हि चिन्तिते ध्यातो हरति यत् पापं स्वप्ने दृष्टस्तु भावनात् तमुपेन्द्रमहं विष्णुं प्राणतार्तिहरं हरिं जगत्यस्मिन् निराधारे मज्जमाने तमस्यधः हस्तावलम्बनं विष्णुं प्रणमामि परात्परं सर्वेश्वरेश्वर विभो परमात्मन्नधोक्षजा हृषीकेश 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 नमोस्तुते नृसिंहानन्त गोविन्द भूतभावन केशवा दुरुक्तं दुष्कृतं ध्यातं समयाधं नमोस्तुते यन्मया चिन्तितं दुष्टं स्वचित्तवशवर्तिना अकार्यमहदत्युग्रं तत्क्षमं नय केशवा ब्रह्मण्यदेव गोविन्द परमार्थपरायण जगन्नाथ जगद्दत्त
पापं प्रस्मयाच्युत यथा परब्रह्मे साह्याह्ने मध्याह्ने च यथा निशि कायेन मनसा वाचा कृतं पापं जानता जानता च हृषीकेश पुण्डरीकाक्ष माधव नामत्रयोच्चारणतः पापं यातु ममक्षयं शरीरं मे हृषीकेश पुण्डरीकाक्ष माधव पापं प्रशमयात्वं वा कृतं मम माधव यद्भुञ्जन् यत् स्वपन् तिष्ठन् गच्छन् जागर्ति यदा स्थितः कृतवान् पापमधाहं कायेन मनसा गिरा यत् स्वल्पमपि यत् स्थूलं कुयोन्यनरकावहं तद् यातु प्रशमं सर्वं वासुदेवानुकीर्तनात् परं ब्रह्म परं धाम पवित्रं परमं च यत् तस्मिन् प्रकीर्तिते विष्णु यत् पापं तत् प्रणश्यतु यत् प्राप्य न निवर्तन्ते गन्धस्पर्शादिवर्जितं सूर्यस्तत्पदं विष्णुस्तत्सर्वं समयद्वधम् पापप्रणाशनं स्तोत्रं यः पठेत् शृणुयादपि शारीरै मानसैवाज्यैः कृतैः पापैः प्रमुच्यते सर्वपापग्रहादिभ्यो याति विष्णोः परं पदं तस्मात् पापे कृते जप्यं स्तोत्रं सर्वादमर्दनं प्रायश्चित्तमधौधानां स्तोत्रं निवृत्तकृते वरं प्रायश्चित्तैः स्तोत्रजपैर्वृतैः नश्यति पातकम् श्रीनारायणार्पणमस्तु। पुष्करोवाचः विष्णवे विष्णवे नित्यं विष्णवे विष्णवे नमः नमामि विष्णुं चित्तस्थम् अहङ्कारगतिं हरिं चित्तस्थमीशमव्यक्तम् अनन्तमपराजितं विष्णुमीड्यमशेषेण अनादिनिधनं विभुं विष्णुश्चित्तगतो यन्मे विष्णुर्बुद्धिगतश्च यच्चाहङ्कारगो विष्णुर्यद्विष्णुर्मयि संस्थितः करोति कर्मभूतोऽसौ स्थावरस्य चरस्य च तत्पापं नाशमायातु तस्मिन्नेव हि चिन्तिते ध्यातो हरति यत् पापं स्वप्ने दृष्टस्तु भावनात् तमुपेन्द्रमहं विष्णुं प्राणतार्तिहरं हरिं जगत्यस्मिन् निराधारे मज्जमाने तमस्यधः हस्तावलम्बनं विष्णुं प्रणमामि परात्परं सर्वेश्वरेश्वर विभो परमात्मन्नधोक्षजा हृषीकेश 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 नमोस्तुते नृसिंहानन्त गोविन्द भूतभावन केशवा दुरुक्तं दुष्कृतं ध्यातं समयाधं नमोस्तुते यन्मया चिन्तितं दुष्टं स्वचित्तवशवर्तिना अकार्यमदत्युग्रं तच्छमं नय केशवा ब्रह्मण्यदेव गोविन्द परमार्थपरायण जगन्नाथ जगद्दत्त पापं प्रस्मयाच्युत यथा परब्रह्मे साह्याह्ने मध्याह्ने च यथा निशि कायेन मनसा वाचा कृतं पापं जानता जानता च हृषीकेश पुण्डरीकाक्ष माधव नामत्रयोच्चारणतः
पापं यातु मम क्षयं शरीरं मे हृषीकेश पुण्डरीकाक्ष माधव पापं प्रशमयात्वं वाकृतं मम माधव यद्भुञ्जन् यत् स्वपन् तिष्ठन् गच्छन् जाग्रत् यदा स्थितः कृतवान् पापमधाहं कायेन मनसा गिरा यत् स्वल्पमपि यत् स्थूलं कुयोन्यनरकावहं तद् यातु प्रशमं सर्वं वासुदेवानुकीर्तनात् परं ब्रह्म परं धाम पवित्रं परमं च यत् तस्मिन् प्रकीर्तिते विष्णु यत् पापं तत् प्रणश्यतु यत् प्राप्य नान्यवर्तन्ते गन्धस्पर्शादिवर्जितं सूर्यस्तत्पदं विष्णुस्तत्सर्वं समयद्वधम् पापप्रणाशनं स्तोत्रं यः पठेत् शृणुयादपि शारीरैः मानसैर्वाग्यैः कृतैः पापैः प्रमुच्यते सर्वपापग्रहादिभ्यो याति विष्णोः परं पदं तस्मात् पापे कृते जप्यं स्तोत्रं सर्वादमर्दनं प्रायश्चित्तमधौधानां स्तोत्रं निवृत्तकृते वरं प्रायश्चित्तैः स्तोत्रजपैर्वृतैर्नश्यति पातकम् श्रीनारायणार्पणमस्तु। पुष्करो वाचः विष्णवे विष्णवे नित्यं विष्णवे विष्णवे नमः नमामि विष्णुं चित्तस्थम् अहंकारगतिं हरिं चित्तस्थमीशमव्यक्तम् अनन्तमपराजितं विष्णुमीड्यमशेषेण अनादिनिधनं विभुं विष्णुश्चित्तगतो यन्मे विष्णुर्बुद्धिगतश्च यच्चाहंकारगो विष्णु यद्विष्णुमयि संस्थितः करोति कर्मभूतोऽसौ स्थावरस्य चरस्य च तत्पापं नाशमायातु तस्मिन्नेव हि चिन्तिते ध्यातो हरति यत् पापं स्वप्ने दृष्टस्तु भावनात् तमुपेन्द्रमहं विष्णुं प्राणतार्तिहरं हरिं जगत्यस्मिन् निराधारे मज्जमाने तमस्यधः हस्तावलम्बनं विष्णुं प्रणमामि परात्परं सर्वेश्वरेश्वर विभो परमात्मन्नधोक्षजा हृषीकेश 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 नमोस्तुते नृसिंहानन्त गोविन्द भूतभावन केशवा दुरुक्तं दुष्कृतं ध्यातं समयाधं नमोस्तुते यन्मया चिन्तितं दुष्टं स्वचित्तवशवर्तिना अकार्यमहदत्युग्रं तच्छमं नय केशवा ब्रह्मण्यदेव गोविन्द परमार्थपरायण जगन्नाथ जगद्दत्ता पापं प्रश्मयाच्युत यथा परब्रह्मे साह्याह्ने मध्याह्ने च यथा निशि कायेन मनसा वाचा कृतं पापं जानता च हृषीकेश पुण्डरीकाक्ष माधव नामत्रयोच्चारणतः पापं यातु मम क्षयं शरीरं मे हृषीकेश पुण्डरीकाक्ष माधव पापं प्रशमयात्वं वाकृतं मम माधव यद्भुञ्जन् यत् स्वपन् तिष्ठन् गच्छन् जाग्रत् यदा स्थितः कृतवान् पापमधाहं
कायेन मनसा गिरा यत्स्वल्पमपि यत् स्थूलं कुयोन्यनरकावहं तद्यातु प्रशमं सर्वं वासुदेवानुकीर्तनात् परं ब्रह्म परं धाम पवित्रं परमं च यत् तस्मिन् प्रकीर्तिते विष्णु यत्पापं तत्प्रणश्यतु यत्प्राप्य नान्यवर्तन्ते गन्धस्पर्शादिवर्जितं सूर्यस्तत्पदं विष्णुस्तत्सर्वं समयद्वधम् पापप्रणाशनं स्तोत्रं यः पठेत् शृणुयादपि शारीरैः मानसैर्वाग्यैः कृतैः पापैः प्रमुच्यते सर्वपापग्रहादिभ्यो याति विष्णोः परं पदं तस्मात् पापे कृते जप्यं स्तोत्रं सर्वादमर्दनं प्रायश्चित्तमधौधानां स्तोत्रं निवृत्तकृते वरं प्रायश्चित्तैः स्तोत्रजपैर्व्रतैः नश्यति पातकम् श्रीनारायणार्पणमस्तु। पुष्करो वाचः विष्णवे विष्णवे नित्यं विष्णवे विष्णवे नमः नमामि विष्णुं चित्तस्थं अहंकारगतिं हरिं चित्तस्थमीशमव्यक्तम् अनन्तमपराजितं विष्णुमीड्यमशेषेण अनादिनिधनं विभुं विष्णुश्चित्तगतो यन्मे विष्णुर्बुद्धिगतश्च यच्चाहंकारगो विष्णु यद्विष्णुमयि संस्थितः करोति कर्मभूतोऽसौ स्थावरस्य चरस्य च तत्पापं नाशमायातु तस्मिन्नेव हि चिन्तिते ध्यातो हरति यत् पापं स्वप्ने दृष्टस्तु भावनात् तमुपेन्द्रमहं विष्णुं प्राणतार्तिहरं हरिं जगत्यस्मिन् निराधारे मज्जमाने तमस्यधः हस्तावलम्बनं विष्णुं प्रणमामि परात्परं सर्वेश्वरेश्वर विभो परमात्मन्नधोक्षजा हृषीकेश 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 नमोस्तुते नृसिंहानन्त गोविन्द भूतभावन केशवा दुरुक्तं दुष्कृतं ध्यातं समयाधं नमोस्तुते यन्मया चिन्तितं दुष्टं स्वचित्तवशवर्तिना अकार्यमहदत्युग्रं तच्छमं नय केशवा ब्रह्मण्यदेव गोविन्द परमार्थपरायण जगन्नाथ जगद्दत्ता पापं प्रस्मयाच्युता यथा परब्रह्मे साह्याह्ने मध्याह्ने च यथा निशि कायेन मनसा वाचा कृतं पापं जानता जानता च हृषीकेश पुण्डरीकाक्ष माधवा नामत्रयोच्चारणतः पापं यातु मम क्षयं शरीरं मे हृषीकेश पुण्डरीकाक्ष माधवा पापं प्रशमयात्वं वाकृतं मम माधवा यद्भुञ्जन् यत्स्वपन् तिष्ठन् गच्छन् जागर्य यदा स्थितः कृतवान् पापमधाहं कायेन मनसा गिरा यत्स्वल्पमपि यत् स्थूलं कुयोन्यनरकावहं तद्यातु प्रशमं सर्वं वासुदेवानुकीर्तनात् परं ब्रह्म परं धाम पवित्रं परमं च यत् तस्मिन् प्रकीर्तिते विष्णु यत्पापं तत्प्रणश्यतु
यत्प्राप्य न निवर्तन्ते गन्धस्पर्शादिवर्जितं सूर्यस्तत्पदं विष्णुस्तत्सर्वं समयद्वधम् पापप्रणाशनं स्तोत्रं यः पठेत् शृणुयादपि शारीरैर्मानसैर्वाग्यैः कृतैः पापैः प्रमुच्यते सर्वपापग्रहादिभ्यो याति विष्णोः परं पदं तस्मात् पापे कृते जप्यं स्तोत्रं सर्वादमर्दनं प्रायश्चित्तमधौधानां स्तोत्रं निवृत्तकृते वरं प्रायश्चित्तैः स्तोत्रजपैर्व्रतैः नश्यति पातकम्। श्रीनारायणार्पणमस्तु।